अथ श्री दीपलक्ष्मी स्तोत्रम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिसापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीम्। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां। भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिसापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीम्। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां। भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा
विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिसापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिसापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने
गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे
परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं
सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले
भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री
सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवासा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां। भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवासा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां। भो दीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवासा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं
ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः
सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं। नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मी प्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले। भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम्। यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु। भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे। सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः देवि त्वद्दृष्टिदृष्टानां
पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम् यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरसमाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिवर्णाङ्गणशोभमानां भोदीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया माम् यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्धोषितवैभवा सा ह्यनन्यकामे हृदये विभातु भो दीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्राश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु यः सर्वसौभाग्ययुक्ता स्यात् लक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यमरिपक्षक्षयसुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम्